ராம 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 ராம். இது ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 43rd Sargam. Here the Anjaneya Swami is announcing one who like to improve their goals and success in every activities, what you have to do. This Taraka mantra is announced by Sri Anjaneya Swami. Because once Sri Ramachandra Murthy asked Sri Anjaneya Swami that I am doing this activity, but I could not succeed for this activity. But you are doing this activity and you are getting succeed. What is behind the secret of this one? For this, Anjaneya Swami said, Swami, there is one Taraka mantra is there. I am saying this is nothing but Sri Rama Jayam. Sri Rama Jayam is the only Taraka mantra. That Taraka mantra, those who are all saying, whenever writing or saying for each and every activity, then the success will get immediately. For this, the mantra announced by Sri Anjaneya Swami as Sri Rama Jayam. All are requested to pray for yourself and universe to get good health and good wealth. त्रिशद्वारिंशः सर्गः श्रीरामजय प्रकटनम्. तदः सकिङ्खरान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया शैत्यप्रसादौ न विनाशितः तस्माद् प्रसादाम् अभ्यमेवमं विद्वंसयाम्यहम् इति सञ्चित्य मनसा हनुमान् दर्शयं बलं शैत्यप्रसादामाप्लुप्य मेरुशृङ्गमिवोद्धमम् आरुरोह हरिश्रेष्ठो हनुमान् मारुदात्मजः आरुह्य गिरिशङ्कासं प्रसादं हरियूदभः बभौ सहुमजादेजा प्रतिशूर्यैवोदितः सम्पृक्ष्य चतुर्दर्शं शैत्यप्रसादमुत्तमम् हनुमान् प्रज्वलत् लक्ष्म्या भार्योद्रोपमा अभवत् स भूत्वा सुमहागाय प्रभावदु मारुदात्मजः पुञ्चमा स्फोटयामास लङ्कां शब्देन पूरयन् दस्या स्फोटितशब्देन महदाश्रोर्तगादिनाः पेदुर्विहङ्गमास्तत्र शैत्यबालच्च मोहिताः अस्त्रविजयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिबालितः गोसलेन्द्रस्य दासो अहं रामस्याक्लिष्टकर्मणः निघन्ता शत्रुसैन्यानं हनुमान् मारुदात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलापिस्तु प्रहरदः पादपैश्च सहस्रचै दर्शयित्वा पुरीं लङ्काम् अभिविद्या समैथिलीं कमिष्यामि संवृतार्दो मिषदां सर्वरक्षसाम् एवमुक्त्वा विमानाः सैदन्यसिदां हरियूदभः ननाद भीमनिर्हृतो रक्षसान् जनयन् भयं देन शब्देन महता शैत्यबाला शतं ययुः गृहीत्वा विविधानस्त्रान् प्राशान् गड्गान् परश्वतान् विसृजन्तो महागाय मारुतिं बर्वरायन् विचित्राभिः कदापि ते परिगैः काञ्चनागदैः
आजग्नुर्वानश्रेष्ठं बाणैश्चादिद्यषन्निभैः आवर्दैव गङ्गायोस्तोष्य विबोळो महान् परिशिप्य हरिश्रेष्ठं च बभौ रक्षसां गणः ततो वादात्मजकृतो भीमरुवं समास्थितः प्रसादस्य महान्तस्य स्तम्भं हेम परिष्कृतम् उत्पादयित्वा वेगेन हनुमान् भवनात्मजः तदस्तं प्रमायामास सदद्वारं महाबलः तत्र शाग्निः समभवत् प्राशद्दाशाप्यदह्यदः दह्यमानं धतो दृष्ट्वा प्रासादं हरियूदभः स राक्षससतं हद्वा वज्रेणन्देर इवासुरान् अन्तरिक्षे स्थितः श्रीमानिदं वसनम् अब्रवीत् मातृसानां सहस्राणि विसृष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्धिनाम् अडन्ति वसुधां कृत्स्नां वयमन्ये च वानराः दशनकपला केशित् दशगुणोद्धराः केशिन्नाः सहस्रस्य बभूवुस्तुष्य विग्रमाः शन्ति शौकफला केशित् वायो भलो भमाः वैनते भलाः केशित् वायुबलो भमाः अप्रमेयफलाचान्ये तत्राशन् हरियूदभाः अप्रमेयफलाचान्ये तत्राशान् हरियूदभः ईरुग्विदैस्तु हरिभिर्वृदोदन्तनागायुधैः सदैतदसहस्रैश्च कोटिभिर्युधैरभिः आगमिष्यति सुग्रीवः सग्वेषाम् ओ निषूदनः नेयमस्ति पुरीलङ्का न यूयं न च रावणाः यस्मादिष्वाघुना तेन भक्तं वैरं महात्मनाः इति श्रीमद्रामायणे सुन्दरकाण्डे द्विद्वारिंशः सर्गः. Thus he announced Sri Ramajaya mantra. The sage Valmiki in his Ramayanam says the part of Sundarakanda Parayanam, 43rd Sargam. This announcement of Sri Ramajayam is the very powerful mantra. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. Jai Bol Anjaneya Swami ki Jai.